मुनिः प्रतिगृह्णां प्रसादयन् यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् अद्वैतस्य उपक्रमन्यायबाध्यत्वम् इति विषयः। अत्र प्रथमतः उपक्रमाधिकरणन्यायो नाम कः इति उच्यते। अनन्तरम् अयम् उपक्रमाधिकरणन्यायः कथं प्रत्यक्षश्रुत्योर्विषये प्रवर्तते इति क्रमेण निरूप्यते। प्रत्यक्षं श्रुत्यपेक्षया जात्या प्रबलम्। अतः प्रपंचग्राहकं प्रत्यक्षं प्रबलं तेन अद्वैतश्रुतिः बाध्यते इति सिद्धान्तिनाम् अभिप्रायः। शास्त्रं हि प्रमाणांतर विरोधाभाव सापेक्षम्। अतएव वह्निना सिंचति इति वाक्यं न प्रमाणम्। लौकिकं तत् तत्तुल्यं शास्त्रवाक्यमपि अप्रमाणमेव। शास्त्रस्य वेदस्य अप्रामाण्यं मा भूत् इति कृत्वा तस्य शास्त्रस्य अन्यार्थवर्णनं क्रियते। न हि अपौरुषेयं वेदवाक्यम् अप्रमाणं भवितुमर्हति। एवञ्च प्रपंचग्राहक प्रत्यक्षं प्रमाणान्तरं तद्विरोधकं अद्वैतश्रुतेः यथाश्रुतार्थे प्रामाण्यं नास्ति इति स्थितिः। प्रपंचग्राहक प्रत्यक्ष अविरोधेनैव शास्त्रस्य अर्थवर्णनं कर्तव्यम् इति सिद्धान्तिनां स्थितिः। अत्र उपक्रमन्यायः कथं प्रवर्तते इति चेत् उच्यते। तृतीयाध्यायस्य तृतीयपादे प्रथममेव इदम् अधिकरणं वर्तते, उपक्रमाधिकरणम् इति पूर्वमीमांसायाम्। अग्नेः ऋग्वेदः, वायोः यजुर्वेदः, आदित्यात् सामवेदः इति प्रथमतः अर्थवादवाक्यानि सन्ति। अग्नेः ऋग्वेदः इति रीत्या वेदानाम् उत्पत्तिस्तु वस्तुतः नास्ति। अपौरुषेयस्य वेदस्य उत्पत्तिरेव नास्ति। अग्न्यादिना वेदानां जातत्वमपि नास्ति। तर्हि अयम् अर्थवादः। तदनन्तरम् उच्चैः ऋचा क्रियते उपांशु यजुषा उच्चैः साम्ना इति पठितम्। तत्र ऋगादिशब्दाः किं पराः इति विचारः। ऋगादिशब्दाः मंत्रपराः इति मीमांसायामेव द्वितीयाध्याये निर्णीतम्।
तर्हि ऋगादिशब्दानां मंत्रपरत्वात् उच्चैस्त्वादयो धर्माः मंत्रनिष्ठाः इति एकः पक्षः। तत्र द्वितीयः पक्षः उच्चैस्त्वादयः वेदधर्माः इति। तत्र पूर्वपक्षी मन्यते उच्चैस्त्वादयः धर्माः ऋगादि मंत्राणामेव। कुतः? उच्चैः ऋचा क्रियते इत्यत्र विधिः दृश्यते। उच्चैः ऋचा क्रियते इति विद्युद्देशवाक्यम्, विधिघटितवाक्यं विद्युद्देशः इत्युच्यते। तत्र अग्नेः ऋग्वेदो जायते इत्यादि वाक्यम् अर्थवादवाक्यम्, विधिशेषः अर्थवादः। एवञ्च विधिशेषभूतानाम् अर्थवादानां प्रधानभूत विधिवाक्यापेक्षया दुर्बलत्वम्। अपि च विद्युद्देशः अप्राप्तविषयकः, अर्थवादो हि न अप्राप्तविषयकः। अतः विद्युद्देश अनुरोधेन अर्थवादानां नयनं कर्तव्यम्। अर्थवादास्तु लक्षणयापि दीयमानः न दोषम् आवहति। अतएव वायुर्वै क्षेपिष्ठा देवता इत्यादौ लक्षणया प्राशस्त्यपरत्वं स्वीक्रियते अर्थवादानां। न विधौ परशब्दार्थः इति वर्तते। विधिवाक्ये लक्षणा नास्ति इत्यत्र तदेव प्राचीनवाक्यं प्रमाणम्। एवञ्च विधिवाक्ये लक्षणादिना निर्वाहो नास्ति, अर्थवादवाक्ये तु लक्षणादिना निर्वाहः कर्तुं शक्यते इति ऋग्वेदादिशब्दाः लक्षणया ऋगादि मंत्रपराः। उच्चैः ऋचा क्रियते इत्यत्र ऋक् शब्दः मंत्रपर एव इति पूर्वपक्षः। अत्र सिद्धान्तः वेदो वा प्रायदर्शनादि। प्राये दर्शनात्, प्राये उपक्रमे दर्शनात्। उपक्रम शब्दस्य उपक्रमस्थ अर्थवादः। वेदवाचक अनेक पद घटितः उपक्रमस्थः अर्थवादः। तादृश उपक्रमस्थ अर्थवादे दर्शनात् कस्य दर्शनात्? अग्रेः ऋग्वेदः, वायोः यजुर्वेदः इत्यादेर्दर्शनात्, अथवा दर्शनादित्यस्यैव श्रुतेः इत्यर्थः। अग्नेः ऋग्वेदः, वायोर्यजुर्वेदः इत्यादि दर्शनात् इत्यादि श्रुतेः इत्यर्थः।
अतः वेदः वेदः तत्र वेदः एव अत्र ग्राह्यः। वेदशब्दः उपक्रमगतः असञ्जातविरोधित्वात् यथाश्रुतार्थः एव सः। उपसंहारगतं ऋगादिपदं सञ्जातविरोधि, अतः तत्र अन्यथा अर्थवर्णनं कर्तुं शक्यते उपक्रमानुरोधेन। ऋगादिशब्दस्य उपसंहारगतस्य यथाश्रुतार्थत्वे कश्चन विरोधः भवति। अग्नेः ऋग्वेदः इत्यत्र वेदः पठितः, उच्चैः ऋचा क्रियते इत्यत्र मन्त्रे प्रसिद्धः ऋक् शब्दः पठितः। तत्र तयोः विरोधः भवति। तत्र वेदसामान्यम् उक्तम्, अत्र मन्त्र एव उक्तः इति चेत् विरोधः। कः विरोधः? उपक्रम उपसंहारयोः एकवाक्यता भवति। एकवाक्यतायाः अननुगुणता भवति। इदानीम् एकवाक्यतायाः विद्यमानायाः रक्षणं कर्तव्यं। यदि उभयत्रापि यथाश्रुतार्थः एव यदि स्वीक्रियते तदा एकवाक्यतायाः श्रुतायाः भङ्गः भवति। तर्हि किं कर्तव्यम् इति चेत् उपक्रमः एव आश्रयणीयः। तत्र पश्यन्तु, अग्नेः ऋग्वेदः अजायत इति वाक्यमस्ति। तत् यद्यपि इदं वाक्यम् अर्थवादः, तथापि वेदसम्बन्धितया किमपि विधास्यते इति ज्ञायते। अर्थवादानाम् इति शेषतयैव प्रामाण्यम्। अत्र तु ऋग्वेदः इति शब्दः वर्तते, तर्हि वेदसम्बन्धि किञ्चित् विधि विधास्यते इति ज्ञायते विधिवाक्ये। तर्हि विधेयं किमिति अपेक्षा वर्तते। उच्चैः ऋचा क्रियते इति वाक्यं यदा श्रूयते तदानीं तत्र ऋक्शब्दः एव श्रूयते। वेदैकदेशवाची ऋक्शब्दः श्रूयते। पूर्वं तु वेदसम्बन्धि किञ्चित् विधास्यते इत्युक्तं, ऋक्शब्दस्तु तस्यैव अनुवादः। अनुवादः सन् ऋक्शब्दोऽपि ऋग्वेदपरः इति अर्थं लम्भयति। आचार्यः, पूर्वमुक्तं विद्युद्देशवाक्यस्य यः अर्थः तदनुगुणतया अर्थवादस्य नयनं कर्तव्यं लक्षणमाश्रित्य कथञ्चित् पूर्वपक्षिणा उक्तं। तस्य समाधानं वैपरीत्येन वैपरीत्येन इदानीम् उच्यते। सिद्धान्तः किल, तत्र युक्तिः उच्यते। तत्र विद्युद्देशे ऋक्शब्दः वर्तते। विद्युद्देशे विद्यमानः ऋक्शब्दः अनुवादः। अग्नेः ऋग्वेदः इति यः वेदशब्दघटितः प्रयोगः शब्दः वर्तते, स एव शब्दः अत्र ऋचा इत्यनेन अनुद्यते। यद्यपि विधीयते किञ्चित् उच्चैस्त्वादिकं, परन्तु ऋचा इत्यत्र तु अनुवादः एव स्वीक्रियते। तर्हि अनुवादस्तु पुरोवादसापेक्षः। पुरोवादे तु ऋग्वेदः एव उक्तः इति कृत्वा अत्र ऋचा इत्यनेन ऋग्वेदः एव विवक्षितः। ऋचा ऋग्वेदेन
यत् क्रियते तत् उच्चैस्त्वेन कर्तव्यम्। ऋग्वेदेन यत् क्रियते तत् उच्चैस्त्वेन कर्तव्यम्। उच्चैस्त्वं तु शब्दधर्मः। यत् क्रियते इत्युक्तौ तत्र क्रियमाणवस्तुनि उच्चैस्त्वं कथं भवति इति प्रश्ने तत्र शब्दद्वारैव इति समाधानम्। पूर्वपक्षी किमुक्तवान्? विद्युद्देशः प्रधानभूतः, अर्थवादस्तु शेषभूतः, तदनुसारेणैव निर्णयः कर्तव्यः इत्युक्तवान्। तस्य समाधानम् इदानीं वक्तव्यम्। लब्धात्मनः प्रधानस्य बलीयस्त्वं गुणात् भवेत्। विद्युद्देशस्तु अलब्धात्मा लब्धात्मानं न बाधते। तत्र विद्युद्देशः प्रधानभूतः, सः बलीयान् एव, परन्तु लब्धात्मा नास्ति। अतः लब्धात्मा यः अर्थवादः सः अलब्धात्मानं विद्युद्देशं बाधते। असञ्जात विरोधित्वात् अर्थवादो यथाश्रुतः आस्थेयः तद्विरुद्धस्य विद्युद्देशस्य लक्षणम् इति। तत्र लब्धात्मा इति शब्दः वर्तते। लब्धात्मा इति शब्दार्थः उच्यते चेत् लब्धात्मा इति शब्दः उच्यते चेत् अन्योपि प्रश्नः अत्र समाहितो भविष्यति। वदामि। लब्धात्मा नाम अग्नेः ऋग्वेदः अजायत इति वाक्यं श्रुतं चेत् यथाश्रुतार्थे वर्णिते शाब्दबोधः निराकाङ्क्षः। शाब्दबोधः निराकाङ्क्षः। अग्नेः ऋग्वेदः अजायत। लब्धात्मा अर्थवादः उच्चैः ऋचा क्रियते इत्यत्र तत्र लब्धात्मकत्वं नास्ति। नाम ऋचा इति पदं विना तस्य वाक्यस्य लब्धात्मकत्वं नास्ति इति वा? तथा नास्ति। उच्चैः ऋचा क्रियते इत्यत्र यथाश्रुतार्थे वर्णिते शाब्दबोधः निराकाङ्क्षः न भवति। निराकाङ्क्षता न भवति तत्र। कुतः इति चेत् पूर्वम् अर्थवादवाक्यं पठितम्। अर्थवादवाक्यपठनकाले उच्चैः ऋचा क्रियते इति वाक्यं नास्ति। असञ्जात विरोधि तत्। अस्य वाक्यस्य पठनकाले उच्चैः ऋचा क्रियते इति वाक्यस्य पठनकाले तद्वाक्यं जागर्ति, अर्थवादवाक्यं जागर्ति। तस्मिन् वाक्ये तावत् वेदशब्दः वर्तते। वेदसम्बन्धि किञ्चित् अत्र विधातव्यम् इति ज्ञायते। यदि यथाश्रुतार्थः ऋन्मन्त्रः एव स्वीक्रियते तर्हि किं भवति? तस्य विरोधः भवति। अतः अयं शाब्दबोधः जातश्चेदपि निराकाङ्क्षता नास्ति। तद्विरोधः भवति किल इति शङ्का तिष्ठत्येव। अतः वाक्यते। न केवलं तत् अस्माभिः पूर्वम् उक्तमस्ति। अर्थवादवाक्ये लक्षणा कर्तुं शक्यते। प्राशस्त्ये लक्षणा वायुर्वैक्षेपिष्ठात् इत्यादौ दृष्टा। तद्वत् अत्रापि लक्षणा कर्तुं शक्यते अर्थवादे। विधिवाक्ये तु लक्षणा कर्तुं तु न शक्यते किल। विधिवाक्ये तु लक्षणा कर्तुं न शक्यते किल इति प्रश्नः। न विधो परशब्दार्थः
इति हि वदन्ति प्राचीन। तत्र उच्यते विधिवाक्येपि लक्षणा कर्तुं शक्यते। यथाश्रुतार्थः यदि निराकांक्षतया न पर्यवस्यति तदानीं विधिवाक्येपि लक्षणा कर्तुं शक्यते। अत एव वायव्यति श्वेतमालभेद इत्यत्र आङ्पूरकलघुधातोः यागे लक्षणा उच्यते। न हि यागः इव स्पर्शः द्रव्यदेवता विशिष्टः। यागस्तु द्रव्यं देवताञ्च आक्षिपति, न हि स्पर्शः देवताम् आक्षिपति। अतः स्पर्शार्थकस्य आलभतेः लक्षणा स्वीक्रियते। एतेन किम् आयाति? विधिवाक्यस्थलेपि स्वार्थबोधस्य समाप्त्यर्थं लक्षणा तु इष्टा। अर्थवादस्थले तु स्वार्थबोधे समाप्तेपि प्राशस्त्यादौ लक्षणा क्रियते। अयमेव भेदः। विधौ परशब्दः अर्थवादस्थले स्वार्थबोधः जातश्चेदपि वायुर्वै क्षेपिष्ठा देवता, अत्र अर्थः समाप्तः, अर्थबोधो जातः, तदानीमपि तत्र लक्षणा भवति, प्राशस्त्य लक्षणा क्रियते। तथा विधिवाक्ये नास्ति इति न विधौ परशब्दार्थः इति वाक्यस्य अर्थः। अवगतं वा? इदं तत्र किं भवति? एवं स्थिते प्रत्यक्ष आगमयोः विषयेपि अयं न्यायः सञ्चाल्यते। प्रत्यक्षं तावत् असञ्जात विरोधी, आगमस्तावत् प्रत्यक्ष सापेक्षः। प्रत्यक्ष सापेक्षः आगमः प्रत्यक्ष अविरोधेनैव नेतव्यः इति कृत्वा प्रमाणान्तर विरोधाभाव संपादनार्थम् अद्वैत आगमस्य भवदुक्त निर्विशेष परत्वं न वक्तव्यम् इति स्थितिः। अडियन् आदौ प्रत्यक्षस्य जात्या प्राबल्यम् इत्युक्तं। जात्या प्राबल्यं नाम किम् अडियन्? जात्या प्राबल्यं नाम प्रमाणानि सन्ति। प्रत्यक्षम्, अनुमानं, शब्दः इति त्रीणि प्रमाणानि। पंच प्रमाणानि इति केचन वदन्ति, षड् प्रमाणानि इति अन्ये वदन्ति, चत्वारि प्रमाणानि इति गौतमः वदति। परन्तु एतेषां प्रमाणानां मध्ये प्रत्यक्षं जात्या प्रबलं। जात्या नाम प्रत्यक्षपूर्वकत्वात्। प्रत्यक्षपूर्वकत्वात् अन्येषां प्रमाणानां प्रत्यक्षं तावत् जात्या प्रबलम् इति तेषाम् आशयः। अस्तु, अत्र पुनः प्रश्नः क्रियते। यत्र एकवाक्यता प्रतीयते तत्र तावत् भवदुक्ता रीतिः भवतु। अग्नेः ऋग्वेदः अजायत, उच्चैः ऋचा क्रियते। तत्र एकवाक्यता प्रतीयते। तत्र एकवाक्यतायां प्रतीतायां प्रतीत एकवाक्यता भङ्गस्तु न कर्तव्यः। यदि भवान् अर्थभेदं स्वीकरोति एकवाक्यतायाः भङ्गः स्यात् इति। तत्र अन्यदपि उदाहरणम् उच्यते। एतादृशस्थले असञ्जातविरोधित्वन्यायः प्रवर्तते।
प्रजापतिर्वरुणाय अश्वमनयत् तस्वान् देवतामार्च्छत् सपर्यदीर्यत सयेतं वारुणं चतुष्कपालमपश्यत्। इति तत्र वर्तते। तत्र यावतोऽश्वान् प्रतिगृह्णीयात् तावतो वारुणान् चतुष्कपालान् निर्वपेत् इति वर्तते। प्रजापतिर्वरुणाय अश्वम् अनयत् इत्यत्र दाता उक्तः प्रजापतिः सस्वां देवतामार्च्छत् सपर्यदीर्यत स एकं वारुणं चतुष्कपालमपश्यत् तन्निरोपत् ततो वै सवर्णपाशादमुञ्चत वरुणो वा एतं गृह्णाति योऽश्वं प्रतिगृह्णाति यावतोऽश्वान् प्रतिगृह्णीयात् तावतो वारुणान् चतुष्कपालान् निर्वपेत् इति वर्तते। तत्र प्रथमतः दाता उक्तः, अनन्तरं यावतः अश्वान् प्रतिगृह्णीयात् तावतो वारुणान् चतुष्कपालान् निर्वपेत् इत्यत्र प्रतिग्रहीतुः इष्टिः उक्ता। प्रतिगृह्णीयात् तावतः वारुणान् चतुष्कपालान् पुरोडाशान् निर्वपेत् इति। तत्र उपक्रम उपसंहारयोः विरोधः वर्तते। तत्र किम् उच्यते? तत्र उपसंहारस्थ वाक्यस्य अन्यथा नयनं क्रियते। यावतः अश्वान् प्रतिगृह्णीयात् इत्यत्र प्रतिग्राहयेत् इति अर्थवर्णनं क्रियते। यथाश्रुतार्थः यदि स्वीक्रियते एकवाक्यतायाः भङ्गो भवति। प्रतिगृह्णीयात् इत्यत्र ग्रह उपादाने इति धातुः। धातोः निजं तत्त्वं यद्यपि न श्रूयते तथापि अंतर्भावित निजं तत्त्वं स्वीकृत्य निर्णय क्रियते, अन्यथा एकवाक्यतायाः भङ्गः भवति। प्रकृते प्रत्यक्षश्रुत्योः एकवाक्यत्वं नास्ति। वदामः यथा यत्र तु एकवाक्यता परस्परं न प्रतीयते तत्र तु पूर्ववृत्तस्य अपेक्षां विना लब्धसत्ताकम् उत्तरं वाक्यं विरुद्धार्थकं चेदपि स्वार्थं बोधयत्येव। अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे षोडशिनं गृह्णाति इति वाक्यद्वयम्। तत्र अतिरात्रे षोडशिनं गृह्णाति इति वाक्यं पूर्वं पठितम् इति मन्यते। तद्वाक्यपरिशीलनं विनैव नातिरात्रे षोडशिनं गृह्णाति इति वाक्यं स्वार्थं बोधयति इति स्वीकुर्मः। कुतः? पूर्ववाक्यार्थ सापेक्षता अस्मिन् द्वितीयवाक्ये स्वार्थबोधाय नास्ति। तर्हि किं क्रियते? तत्र उभयोर्वाक्ययोः प्रामाण्यं स्वीक्रियते। उभयोर्वाक्ययोः प्रामाण्यं स्वीक्रियते चेत् तर्हि विकल्पः क्रियते। एवञ्च अद्वैतागमस्य प्रत्यक्षेण एकवाक्यता नास्ति, प्रत्यक्षं वाक्यमेव नास्ति। अद्वैतागमस्तु वाक्यं, तयोः कथम् एकवाक्यता भवति? एकवाक्यतायाः एव अभावात् अद्वैतागमः स्वार्थम् अद्वैतं पूर्ववृत्तम् अविगणय्य एव बोधयितुं शक्नोति इति। यदि तावत्
एवं न स्वीक्रियते तर्हि अपच्छेदस्थलेपि ज्ञानां बोधकत्वं न स्यात्। पूर्वं परम अजातत्वात् अबाधित्वैव जायते, परस्य अनन्यथोत्पादात् नाद्याबाधेन संभवः इति कश्चन श्लोकः वार्तिके पठितः। तत्र पूर्वं यत् शास्त्रं भवति तत् परम् अबाधित्वैव जायते, परस्य अजातत्वात्। परं तावत् अनन्यथा उत्पादात् न आद्य अबाधेन संभवः इत्युक्तम्। पूर्वं तावत् परम् अबाधित्वा जायते, परं जायते चेत् पूर्वं बाधित्वैव जायते। पूर्वाबाधेन नोत्पत्तिः उत्तरस्य हि सिद्ध्यति इति न्यायविदः। एवञ्च प्रत्यक्ष आगमयोर्विषये अपच्छेदन्यायः एव प्रवर्तते, उपक्रमन्यायः न प्रवर्तते, एकवाक्यता नास्ति। अत एव लोकेपि इदं रजतम् इति प्रथमतः ज्ञानं जातं, प्रत्यक्षं भ्रमात्मकं जातम्, अनन्तरं नेदं रजतमिति आप्तोपदेशेन पूर्वं जातस्य प्रत्यक्षस्य बाध स्वीक्रियते वा न वा? तत्र उपक्रमन्यायः उच्यते वा न? एकवाक्यता नास्ति तत्र इति प्रश्नः क्रियते। अत्र पूर्वपक्षे सति समाधानं वक्तव्यम्। उपक्रमाधिकरणस्वरूपमुक्तमस्ति, असञ्जात विरोधित्वं नाम किमित्यपि उक्तमस्ति। इदानीं वक्तव्यांशः कः इति चेत् उपक्रमाधिकरणन्यायः प्रत्यक्ष अद्वैत आगम विषये न प्रवर्तते इति शङ्कायां सत्यां कथं समाधानम् इति। तत्र उच्यते भवद्भिः किम् उक्तं? विरुद्धयोः प्रमाणयोः विषये उपक्रमाधिकरणन्यायः प्रवर्तते इति अङ्गीकृतम्, अस्माभिरपि अङ्गीकृतम्। परन्तु भवतः एकवाक्यता उपक्रमाधिकरणस्थले प्रधानयुक्तितया स्वीकृता। अत्र पृच्छामः, एकवाक्यत्वनिश्चयः प्रथमतः भवति, अनन्तरं विरुद्धयोः प्रमाणयोः विरोधशमनं क्रियते इति स्वीक्रियते वा? अथवा विरोधः अस्ति इति कृत्वा प्रमाणयोः विरोधशमनं प्रथमतः कर्तव्यम्, एकवाक्यता सिद्धिः फलम् इत्युच्यते। एकवाक्यता निश्चयः प्रथमतः, अनन्तरं प्रमाणयोः सम्भावितः विरोधः परिह्रियते इति पक्षो वा? विरोधशमनं कृत्वा एकवाक्यतायाः स्थापनं क्रियते वा इति चेत् प्रथमतः एकवाक्यत्वनिश्चयः, अनन्तरं प्रमाणयोः विरोधशमनम् इति तु नास्ति। पश्यतु, समिधो यजति, तनूनपातं यजति, इडो यजति, बर्हिर्यजति, स्वाहाकारं यजति, इत्थं दर्शपूर्णमासाभ्यां यजेत इति दर्शपूर्णमासवाक्यस्य समिदादिवाक्यस्य च एकवाक्यता तावत् काचन कल्पिता वर्तते। इदं महावाक्यं कल्पितं वर्तते, तत्र एकवाक्यता स्वीक्रियते। इदं महावाक्यं स्वार्थबोधं जनयति। ततः पूर्वं
ततः पूर्वं समिदादि वाक्यानि स्वार्थबोधं जनयन्त्येव एवमेव अर्थवादवाक्यम् अग्नेः ऋग्वेदः अजायत इति वाक्यम् उच्चैः ऋचा क्रियते इति वाक्यं च स्वार्थबोधं प्रथमतः जनयति। अनन्तरम् एकवाक्यता निश्चयः कर्तव्यः। परन्तु एवं वक्तुं न शक्यते भवता। उच्चैः ऋचा क्रियते इति वाक्यार्थ निर्णयो जातः। अग्नेः ऋग्वेदः अजायते इति वाक्यार्थोऽपि निश्चितः चेत् ततः परम् अस्य अधिकरणस्य किं कार्यमस्ति? अस्य अधिकरणस्य यो न्यायः तन्न्यायस्य प्रवृत्तिरेव न भवति। यदा भवता किम् उक्तम्, एकवाक्यता निश्चये सति तदनन्तरं विरोधशमनम् इत्युक्तम्। एकवाक्यता निश्चयः कदा भवति? तत्र वाक्यद्वयमपि स्वार्थं दृढतया यदा बोधयति तदानीमेव। यदि दृढतया बोधयति तर्हि ऋचा क्रियते इत्यत्र ऋक् शब्दस्य कोऽर्थः इति विचार एव नावश्यकः। तत्र एकवाक्यता निर्णयार्थमेव हि वयं पूर्व अबाधेन उत्तरवाक्यार्थं निर्णयामः। यदि एकवाक्यता नापेक्षिता तर्हि किमर्थं वयम् अग्नेः ऋग्वेदः अजायत उच्चैः ऋचा क्रियते इति वाक्ययोः विषये विचारं कुर्मः। तदेकं वाक्यम् इदम् अन्यत् वाक्यम्। अस्मिन् वाक्ये ऋक् शब्दस्य यः कोऽपि अर्थः भवतु, तेन किम्? एकवाक्यता निर्णयार्थमेव हि वयं पूर्व अबाधेन उत्तरवाक्यस्य अर्थवर्णनं कुर्मः, लक्षणया निर्वाहं कुर्मः। अनेन अधिकरणेन एकवाक्यता निश्चयः यदि स्वीक्रियते तर्हि अन्योन्याश्रयः। इदम् अधिकरणम् एकवाक्यतां निश्चाययति चेत् एकवाक्यतायां निश्चितायाम् इदम् अधिकरणं प्रवर्तते। अनेन अधिकरणेन एकवाक्यता निश्चयः भवति इति चेत् अन्योन्याश्रयः भवति। एकवाक्यतां निश्चित्य विरोधपरिहारः क्रियते। विरोधपरिहारे कृते सति एकवाक्यता स्थापनं भवति इति अन्योन्यः। एवं विरोधपरिहारः येन न्यायेन भवति तन्न्यायेन एकवाक्यता निश्चयः भवति इति अन्योन्याश्रयः भवति। अतः एवं वक्तव्यं, विरोधशमनं प्रमाणयोः अनेन अधिकरणेन कर्तव्यम्। तेन एकवाक्यता तावत् निश्चीयते। प्रथमतः एकवाक्यता निश्चयः इति नास्ति चेत् तत्र उच्यते विरुद्धार्थकत्वेन भासमानयोः प्रमाणयोः पूर्वोत्तरप्रमाणयोः विरोधशमनम् अधिकरणकृत्यम्। विरुद्धार्थत्वेन भासमानयोः प्रमाणयोः विरोधाभाव संपादनम् अधिकरणस्य कृत्यम्। एकं प्रमाणं प्रत्यक्षम्, अन्यत् प्रमाणम् आगमः। वस्तुतः विरोधो नास्ति। विरुद्धार्थत्वेन भासमानयोः प्रत्यक्ष आगमयोरपि विरोधशमनाय एतदधिकरणं प्रवर्तते। प्रत्यक्षागमयोरपि विरोधशमनाय एतदधिकरणप्रवृत्तौ बाधकाभावात्। अवगतं वा? तर्हि तु प्रत्यक्षविषयेपि इदम् अधिकरणं प्रवर्तताम्। प्रत्यक्षम् एकं प्रमाणम्, आगमः अद्वैतविषयकः अपरं प्रमाणम्। तयोः विरोधः वस्तुतो नास्ति सिद्धान्ते, विरुद्धार्थकत्वेन भानम् अस्ति।
अविरोध सम्पादनं क्रियते अस्मिन् अधिकरणे को विरोधः इति। तदुपरि वदति लब्धस्वरूपं यत् प्रमाणम् अस्ति तदविरोधेन उत्तरप्रमाण उदयः इति। प्रकृते लब्धस्वरूपं प्रमाणम् उपक्रमाधिकरणे अग्नेः ऋग्वेदः इति अर्थवादः। दार्ष्टान्तिके लब्धस्वरूपं प्रमाणं प्रत्यक्षं प्रत्यक्षं प्रपञ्चग्राहकं लब्धस्वरूपं तद अविरोधेन उत्तरप्रमाणस्य उदयः वक्तव्यः। तथा च एकवाक्यता सिद्धिः फलं भवति। विषयवाक्यस्थले उपसंहारवाक्यस्य उपक्रमवाक्यानुरोधेन अर्थवर्णनेन एकवाक्यता सिद्धिः। प्रकृते तु एकवाक्यता सिद्धिः मास्तु। प्रत्यक्ष आगमस्थले एकवाक्यता नास्ति चेदपि उपक्रमाधिकरण न्यायः प्रवर्तते इति। एकवाक्यता अस्ति चेदेव उपक्रमाधिकरण न्यायः प्रवर्तते इति कथं वक्तुं शक्यते इति चेत् सर्वाणि हवायिमानि भूतानि आकाशादेव समुत्पद्यन्ते इति वर्तते। तत्र अनुवादः हा वै हा वै इति प्रसिद्धिद्योतक शब्दः वर्तते। अनुवादकम् इदं तेन पुरोवादः अपेक्षितः। पुरोवादः प्रसिद्ध कारणवाक्यविशेषः अपेक्षितः। तद्वाक्यं तु अत्र नास्ति। तथापि उपक्रमाधिकरणन्यायः प्रवर्तते। एकवाक्यता नास्ति चेदपि उपक्रमाधिकरणन्यायः प्रवर्तते। तर्हि भाट्टदीपिकायाम् अन्यत्र मीमांसाग्रन्थे एकवाक्यत्वम् अपेक्षितम् इति कथम् उक्तम् इति चेत् एकवाक्यता तत्र सम्भाविता वर्तते, प्रायः भवति इत्यर्थः। अत्र अन्योपि दोषः पूर्वपक्षिमते भवति। एकवाक्यता निर्णयानन्तरमेव अस्य अधिकरणस्य प्रवृत्तिः इति यत् उच्यते तर्हि अपच्छेदाधिकरणे एतत् अधिकरणन्यायेन पूर्वपक्षकरणम् असङ्गतं स्यात्। तत्र तु उपक्रमाधिकरणन्यायेन पूर्वपक्षः, सिद्धान्तस्तु अपच्छेदन्यायेन। यदि एकवाक्यता निश्चये सत्येव उपक्रमाधिकरणन्यायः प्रवर्तते इत्युच्यते तर्हि अपच्छेदवाक्यस्थले एकवाक्यत्वमेव नास्ति। एकवाक्यत्वनिश्चयः कथं तत्र भवितुमर्हति? एकवाक्यत्वनिश्चयाभावात् अस्य अधिकरणस्य प्रवृत्तिरेव तत्र शङ्कितुं न शक्यते इति अयोपि दोषः भवति। अत्र आचार्याः इति एते स्वामिनः स्वाचार्याणाम् अभिप्रायान् अत्र योजयन्ति। अस्मिन् प्रकरणे तत्र सगुण निर्गुणवाक्यस्थलेपि उपक्रमन्यायः प्रवर्तते इति। एतावत्पर्यन्तं किम् उक्तं? प्रत्यक्ष आगमस्थले उपक्रमन्यायः प्रवर्तते इत्युक्तम्। इदानीं सगुण निर्गुण वाक्यविषयेपि उपक्रमन्यायः प्रवर्तते। भवता किमुक्तम्? उपक्रमस्थले परस्पर आकांक्षा वर्तते इत्युक्तम्। परस्पर आकांक्षा वा परन्तु एकतरस्य आकांक्षा वा भवतु, परन्तु नियतपौर्वापर्यं तेन सिद्ध्यति। अग्नेः ऋग्वेदः अजायत इत्यत्र वेदशब्दघटितः यः अर्थवादः तत्र वेदसम्बन्धी किञ्चित् विधास्यते इति ज्ञातम्।
उच्चैः ऋचा क्रियते इत्यत्र तदनुसारेण अर्थवर्णनं कर्तव्यम्। तत्र तु नियतपौर्वापर्यं वर्तते। तद्वत् सगुणनिर्गुणवाक्यस्थलेऽपि नियतपौर्वापर्यं वर्तते। सगुणवाक्यं तावत् असञ्जातविरोधी। अतः असञ्जातविरोधि सगुणवाक्यानुसारेण निर्गुणवाक्यस्य अर्थवर्णनं कर्तव्यम् अथवा निर्गुणवाक्यस्य तत्र अप्रामाण्यं वक्तव्यम्। सगुणवाक्यानुसारेण निर्गुणवाक्यस्य अप्रामाण्यं वक्तव्यम्। असञ्जातविरोधित्वन्यायेन अप्रामाण्यं तु वक्तुं न शक्यते। अतः किं क्रियते? सगुणवाक्यानुसारेण निर्गुणवाक्यानाम् अर्थवर्णनं कर्तव्यम् इति रीतिः। तत्र प्रश्नः, निर्गुणवाक्यानुसारेण सगुणवाक्यानां कुतः अर्थवर्णनं न क्रियते? कथम् इति चेत् निर्गुणवाक्यं गुणाभावप्रतिपादकवाक्यं, सगुणवाक्यं गुणाभावाभावप्रतिपादकवाक्यम्। अतः यथा सगुणवाक्यानाम् अनुरोधेन निर्गुणवाक्यार्थवर्णनं क्रियते इत्युच्यते, तथा निर्गुणवाक्यानुरोधेन सगुणवाक्य अर्थवर्णनं क्रियताम् इति प्रश्ने तत्र उच्यते नेहनानास्ति किञ्चन इति वाक्यमस्ति। तत्र किञ्चन इति सर्वनामशब्दः, किञ्चन इति सर्वनामशब्दः यत्किञ्चित् वस्तु अभिधत्ते, किं तद्वस्तु इति अपेक्षायां पूर्वं वाक्यं तत्र चिन्तनीयम्। यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठितः तमेव मन्य आत्मवानम् इति तत्र वर्तते पूर्वं वाक्यम्। इदं बृहदारण्यकवाक्यम्। देहनानास्ति किञ्चन इति वाक्यम् अन्यत्रापि अस्ति, कठोपनिषद्यपि वर्तते। अत्र बृहदारण्यकस्य वाक्यं स्वीक्रियते। देहनानास्ति किञ्चन इत्यत्र किञ्चन इति शब्दः विशेषापेक्षः। यस्मिन् पञ्चपञ्चजनाः आकाशश्च प्रतिष्ठिताः इत्यत्र यदधिकरणकत्वेन एते पदार्थाः उक्ताः तद्भवति ब्रह्म। एवञ्च ब्रह्मात्मकत्वेन सर्वे पदार्थाः पूर्वम् उपात्ताः। नेह नानास्ति किञ्चन इत्यत्र ब्रह्मात्मक भिन्न पदार्थाः निषिध्यन्ते। किञ्चन इत्यनेन ब्रह्मात्मक भिन्नं किञ्चित् उच्यते, तस्य निषेधः क्रियते। नाना शब्दः विना भूतात् न ततस्ति विना तत्स्यात् मया भूतं चराचरम् इत्यादि दर्शनात् विनज्ञां नानजौ इति सूत्रमपि अत्र प्रमाणम्। तत्र असहभूतार्थे एव तत्र अनुशासनं वर्तते। तत्र न सह इति वर्तते, असहभूतार्थे एव विना शब्दः नाना शब्दश्च प्रयुक्तः। एवञ्च प्रकृते ब्रह्मात्मक भिन्नं किञ्चन नास्ति इत्यर्थवर्णनमेव वक्तव्यम्। एवञ्च पूर्वं यस्मिन् पञ्चपञ्चजनाः इति ब्रह्मण्येव बहवः पदार्थाः उक्ताः। इदानीं ब्रह्मण्येव एते पदार्थाः निषिध्यन्ते इत्युक्तौ याहति। ब्रह्मणि पदार्थानाम् मुक्त्यनन्तरं ब्रह्मणि पदार्थाः न सन्ति इति कथनं विरुद्धम् इति। अनन्तरं किञ्चन इति शब्दः वर्तते किल। किञ्चन इति शब्दः अस्माभिरेव पूर्वोक्तरीत्या किञ्चन इति शब्दः अब्रह्मात्मक आकाशात् उपस्थापकः।
अब्रह्मात्मक आकाशादिकं नेह नानास्ति किंचन इत्यनेन निषिध्यते। अयमर्थः इह ब्रह्मणि नाना ब्रह्मात्मक भिन्नं किंचन नास्ति इत्यर्थवर्णनम् अस्माकं सिद्धान्ते स्वीक्रियते। न्याय सुदर्शने श्रुतप्रकाशिकायाम् अन्यत्र एवं रीत्या अर्थवर्णनं कृतं वर्तते। एवमेव साक्षी चेताः केवलो निर्गुणश्च इति श्रुतिः वर्तते। तस्यामपि श्रुतौ निर्गुणः इति शब्दः गुणसामान्याभावप्रतिपादकः अस्ति। गुणसामान्याभावप्रतिपादने साक्षित्वादिकथनं व्यर्थम्। साक्षित्वादिकथनम् अनुपपन्नं स्यात्। साक्षात् द्रष्टरि संज्ञायाम् इति सूत्रं स्मरति च भगवान् पाणिनिः इति भाष्यकारेणापि उक्तमस्ति। साक्षात् द्रष्टरि संज्ञायाम् इति सूत्रे संज्ञायाम् इति उक्तत्वात् अन्यथा अर्थवर्णनं कुर्वन्ति पूर्वपक्षिणः। परन्तु साक्षित्वं हि ज्ञातृत्वे एव भवति इति तु भाष्यकाराणां सिद्धान्तः। तथा च गुणसामान्याभाववत्ता बुद्धिं प्रति गुणवत्ता बुद्धिः प्रतिबन्धिका। वन्यसामान्याभाववत्ता बुद्धिं प्रति महारस्य वन्यवत्ता बुद्धिर् यथा प्रतिबन्धिका तद्वत् साक्षित्वादि गुणकथने गुणसामान्याभावबुद्धिः न भवितुमर्हति। तज्जन्य शाब्दबोधेन प्रतिबद्धत्वात् तथा सति निर्गुणत्वं हे गुणरहितत्वरूपमेव स्वीकर्तव्यं सिद्धान्ते। पूर्वपक्षिणा उक्तं यथा वा षोडशी ग्रहण अग्रहण वाक्ययोः परस्परं तत्र विरोधः नास्ति। त्यजेदेकं कुलस्यार्थे इत्यस्ति। ततः पूर्वं तत्र अस्तु त्यजेदेकं कुलस्यार्थे इति त्यजेदेकं कुलस्यार्थे इति महाभारतश्लोकः। त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् ग्रामं जनपदस्यार्थे आत्मानं पृथिवीं त्यजेत् इति पूर्णश्लोकः। त्यजेदेकं कुलस्यार्थे इति न्यायेन अत्र निर्गुणः इति शब्दः साक्षित्वादि प्रतिपादक श्रुतिश्च तत्र किं त्यक्तव्यं निर्गुण शब्दस्य यथाश्रुतार्थः त्यक्तव्यः। बहूनां साक्षित्वादि प्रतिपादक शब्दानां सत्वात् समन्वयार्थं तेषाम् एकस्य निर्गुण शब्दस्य गुणसामान्याभाव गुणसामान्याभाव प्रतिपादकस्य गुणविशेषाभाव प्रतिपादक परत्वं स्वीकर्तव्यम् इति अर्थः। तत्र अन्यपरत्वं यदि भवान् स्वीकरोति तर्हि षोडशीग्रहण वाक्येपि अन्यपरत्वं स्वीक्रियताम्। अतिरात्रे षोडशनं गृह्णाति नातिरात्रे षोडशनं गृह्णाति इति वाक्यद्वयमस्ति। तत्रापि निषेधवाक्यस्य अन्यपरत्वं स्वीक्रियताम्। कुतः निषेधार्थकत्वं स्वीक्रियते इति चेत् तत्र विरोधः नास्ति, अनुष्ठाने विरोधः नास्ति, विकल्पः स्वीक्रियते। वस्तुनि विकल्पस्तु स्वीकर्तुं न शक्यते। ब्रह्मणः सगुणत्वं निर्गुणत्वं च वक्तुं न शक्यते। वस्तुनि विकल्पः नास्ति, अनुष्ठाने तु विकल्पः अस्ति इति कृत्वा तत्र तु निषेधार्थकत्वं नञः स्वीक्रियते इति। पूर्वपक्षी उक्तवान् यदि भवान् उपक्रमाधिकरणन्यायं स्वीकरोति इदं ज्ञानम् इदं रजतमिति भ्रमो जातः, तदनन्तरम् आप्तोपदेशः नेदं रजतमिति रूपः जातः, तस्यापि आप्तोपदेशस्य इदं रजतमिति भ्रमेण
पूर्वप्रवृत्तेन बाधस्यात् उपक्रमाधिकरणन्यायेन इति तत्र समाधानम् उच्यते इदं रजतम् इति ज्ञानं प्रथमतः जहतं क्षमात्मकं जहतं तदनन्तरं तत्र अप्रामाण्यज्ञाने जाते एव नेदं रजतम् इति वाक्यात् शाब्दबोधो जायते नाम नेदं रजतम् इति वाक्यं श्रुतं चेदपि यावत्पर्यन्तम् इदं रजतम् इति ज्ञाने अप्रमात्व निश्चयः न भवति तावत्पर्यन्तम् आप्तोपदेशादपि शाब्दबोधः न जायते इति तार्किकाणां रीतिः इति उक्तमस्ति। अत्र प्रश्नः इदं रजतम् इति भ्रमः नेदं रजतम् इति आप्तोपदेशं प्रति प्रतिबन्धकः स्यात् नाम इदं रजतम् इति भ्रमेण पूर्वजातेन आप्तोपदेशजनिता मतिः प्रतिबध्येत इति शङ्का तत्र समाधानम् उच्यते इदं रजतमिति ज्ञानानन्तरं नेदं रजतमिति आप्तोपदेशः जातश्चेदपि तज्जन्य शाब्दबोधः न प्रतिबन्धकः तज्जन्य शाब्दबोधानन्तरम् इदं रजतमिति ज्ञाने अप्रामाण्य निश्चयः भवति अप्रामाण्य निश्चयानन्तरं नेदं रजतम् इति अप्रामाण्य पूर्वज्ञान विशेष्यक अप्रामाण्य निश्चय विशिष्ट प्रत्यक्षेण इदं रजतमिति पूर्वोत्पन्नः भ्रमः बाध्यते इत्येव स्वीक्रियते इदं शिरोमणिसम्मतम् इति आचार्याः वदन्ति प्रत्यक्षेण बाध्यते इति उक्तम् शाब्दबोधेन प्रत्यक्षेण इदं रजतम् इति ज्ञानं बाध्यते इति उक्तम् एवं तत्र पूर्वपक्षकः इदं रजतम् इति भ्रमः पूर्वोत्पन्नः इति कृत्वा पाश्चात्यं शाब्दबोधं नेदं रजतमिति आप्तोपदेशजनितं बाधयत इति शङ्का समाधानं किम् इदं रजतमिति ज्ञानं भ्रमात्मकं न बाधते अपि तु नेदं रजतमिति आप्तोपदेशेन यः शाब्दबोधो जायते तदनन्तरं पूर्वोत्पन्नज्ञाने अप्रामाण्यनिश्चये जाते पूर्वोत्पन्नज्ञानविशेषक अप्रामाण्यनिश्चय विशिष्ट शाब्दबोधेन जायमान रजताभाव प्रत्यक्षम् इदं रजतमिति भ्रमं प्रति बाधकम् इति स्वीक्रियते इतः परम् एतेन इति कश्चन ग्रन्थः वर्तते शबरस्वामिना उक्तं तु आश्रित्य अत्र पूर्वपक्षः क्रियते तत्र दृष्टान्तवैधर्म्यं वर्तते इति पूर्वपक्षिणः आशयः तत्र कृष्णवेदपरत्वं स्वीक्रियते उच्चैः ऋचा क्रियते इत्यत्र ऋक्शब्दस्य प्रकृते तथा नास्ति कथम् इति चेत् अग्नेः ऋग्वेदः अजायत उच्चैः ऋचा क्रियते इत्युभयमपि वेदवाक्यम् अपौरुषेयवाक्यं गृहीतप्रमाणभावम् गृहीतप्रमाणभावम् अत्र तावत् अद्वैतश्रुतिः गृहीतप्रमाणभावा अद्वैतश्रुतेः प्रमाणत्वं प्रामाण्यं गृहीतम् परन्तु प्रत्यक्षं भ्रमविलक्षणत्वेन अनिश्चितम् नाम अप्रामाण्यशङ्का वर्तते एव प्रत्यक्षे अप्रामाण्यशङ्का कलुषितं प्रत्यक्षं
शास्त्रजन्यं ज्ञानं तु प्रमेयः शास्त्रस्य प्रमाणभावस्य गृहीतत्वात्। अतः शास्त्रं तावत् यद्यपि परं तथापि शास्त्रं प्रबलं गृहीतप्रमाणभावत्वात्। प्रत्यक्षं यद्यपि पूर्वं तथापि भ्रमविलक्षणत्वेन अनिश्चितमिति कृत्वा प्रत्यक्षं दुर्बलम् इति। अत एव इदं रजतमिति भ्रमः नेदं रजतमिति आप्तोपदेशं न प्रतिपद्याति। तत्र मध्ये काचन शङ्का। तत्र प्रत्यक्षम् अनुमानम् इत्यनयोः बलाबलं कथम् इति चेत् प्रत्यक्षं प्रबलम् अनुमानं मन्थरगामित्वात् दुर्बलम्। तथैव श्रुतिलिङ्गयोः विषयेपि स्वीक्रियते। लिङ्गं मन्थरगामित्वात् श्रुत्यपेक्षया दुर्बलम् इति। प्रत्यक्षे च अनुमाने च यथा लोके बलाबलम् शीघ्र मन्थरगामित्वात् तथैव श्रुतिलिङ्गयोः इति भाष्यकारेण उक्तमस्ति। एवञ्च प्रत्यक्षम् अनुमानापेक्षया यथा प्रबलं तद्वत् श्रुत्यपेक्षयापि प्रत्यक्षं प्रबलं शीघ्रगामित्वात् इति शङ्का। तत्र उच्यते मन्थरगामी यद्यपि श्रुतिवाक्यं तथापि परीक्षितं। किं नाम परीक्षितत्वम् इति चेत् गृहीतप्रमाणभावत्वं प्रमात्व निश्चय आस्कन्दितत्वं श्रुतिजन्यबोधे वर्तते। प्रमात्व निश्चय आस्कन्दितत्वं श्रुतिजन्यबोधे वर्तते। प्रत्यक्षे अप्रामाण्य शङ्का वर्तते। अतः मन्थरगाम्यपि श्रुतिवाक्यं प्रबलमेव इति शङ्का। तद् एतेन निरस्तम् इति वदन्ति आचार्याः। कथम् इति चेत् भवता किमुक्तं यत् परीक्षितं भवति तत् मन्थरगामि चेदपि प्रबलम् इत्युक्तं। प्रत्यक्षं तावत् स्वतः एव परीक्षितं। प्रत्यक्षं तावत् लोकतः स्वतः एव प्रमाणत्वेन निश्चितम्। अडियन् प्रत्यक्षं शङ्का कलुषितम् इति उक्तं खलु? शङ्का कलुषितम् इति उक्तं खलु प्रत्यक्षं? तदेव उच्यते। प्रत्यक्षं तावत् भ्रमविलक्षणत्वेन न निश्चितम् इति पूर्वपक्षिणा उक्तं। तत्र समादधति आचार्याः। प्रत्यक्षं तावत् भ्रमविलक्षणत्वेन न निश्चितम् इति न। प्रत्यक्ष भवता किम् उक्तं परीक्षितं मन्थरगामि चेदपि प्रबलम् इत्युक्तं। प्रत्यक्षस्य परीक्षार्थं समयः नापेक्षितः। स्वतः एव प्रत्यक्षं निश्चितप्रामाण्यकम्। यतः शबरस्वामिनैव तस्मिन् श्लोके प्रत्यक्षे च अनुमाने च लोकसिद्धं बलाबलम् इत्युक्तम्। लोकसिद्धं बलाबलम् इति कथनेन किं भवति? स्वतः एव प्रबलत्वम् इत्यर्थः। स्वतः एव निश्चितप्रामाण्यकत्वं प्रत्यक्षस्य अस्ति इति। न कुत्रचित् प्रत्यक्षम् आभासरूपं भवति इति चेत् तर्हि कुत्रचित् प्रत्यक्षम् आभासरूपम् इति कृत्वा सर्वं प्रत्यक्षम् आभासरूपम् इति भवान् यदि वदेत् तर्हि शब्दजन्य अपरोक्षाकारवृत्तिः स्वीक्रियते विवरणकारमतेन। शब्दजन्य अपरोक्षाकारवृत्तिः अपरोक्षाकारज्ञानं तत्त्वमस्यादि वाक्योत्थं प्रपञ्चं निवर्तयति इति स्वीक्रियते भवद्भिः। तदपि
निवर्तकं न स्यात् तदपि प्रत्यक्षत्वात् तस्यापि प्रत्यक्षत्वात् तदपि हि अनिवर्तकम् इति प्रश्नः भवति। परन्तु तस्य समाधानं तु तैः वक्तुं शक्यते तत् शब्दजन्य अपरोक्षज्ञानं तावत् तत्त्वमस्यादि श्रुतिजन्यम् अतः शङ्का कलुषितुं न इति वक्तुं शक्यते। तदेव उच्यते तत्र उच्यते सः शब्दः तत्त्वमस्यादि शब्दः विशुद्धशब्दः विशुद्ध शब्दरूपकारणजन्यत्वेन तत् प्रत्यक्षं निवर्तकम् तादृशम् अन्यत् प्रत्यक्षं नास्ति तत्र अप्रामाण्ये शङ्कैव नास्ति इति चेत् शब्दत्वेन रूपेण बौद्धागमोऽपि तुल्यः एव तस्यापि अप्रामाण्य शङ्का नास्ति इति कृत्वा तस्यापि प्रामाण्यं स्यात् शून्यवादः तत्र विजयेत न शब्दत्वेन रूपेण तुल्यत्वं बौद्धागमस्य अस्ति चेदपि पौरुषेयत्वात् अप्रामाण्य शङ्का कलुषितः बौद्धागमः वेदस्तु तथा नास्ति इति यदि भवान् वदति तर्हि लौकिकसन्निकर्षजन्यत्वेन सम्भादिप्रत्यक्षस्यापि विशुद्धत्वम् उपवर्षेण उक्तमिति कृत्वा सर्वोऽपि प्रत्यक्षप्रत्ययः प्रमास्यात् तत्र भगवान् उपवर्षः यद् व्यभिचरति न तत् प्रत्यक्षं यद् प्रत्यक्षं न तद् व्यभिचरति इत्युक्तम् इदं वाक्यं शाबरभाष्ये उपाक्तम् उपवर्षः नाम वृद्धिकारः तेन उपवर्षेण किम् उक्तम् तत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म सप्रत्यक्षम् इति तेन तत्सतोः विपर्यासः कृतः व्यत्यासः कृतः तेन किं लब्धं वस्तुतः इन्द्रियसंयोगः यदि भवति तेन जायमानं तु प्रमैव भवति प्रत्यक्षम् इति तेन उक्तमस्ति तदेव अत्र उच्यते यद् व्यभिचरति न तत् प्रत्यक्षम् यद् प्रत्यक्षं न तद् व्यभिचरति इति उपवर्षेण उक्तम् तर्हि उपवर्षेण सम्भादिप्रत्ययोपि सम्भादिप्रत्यक्षमपि शुद्धमित्येव उक्तमस्ति तर्हि तदपि प्रमाणं स्वीक्रियताम् अद्वैतिना किम् उच्यते बौद्धागमः अप्रमाणम् लोके विद्यमानं प्रत्यक्षम् अप्रामाण्य शङ्का कलुषितम् तत्त्वस्यादिवाक्योत्थं प्रत्यक्षं प्रमैव इति त्रिधा तेन व्यवस्था कृता तत्र उच्यते तत्त्वस्यादिवाक्योत्थं प्रत्यक्षं प्रमासे उपवर्षेण सर्वमपि प्रत्यक्षं लौकिकसन्निकर्षजन्यं प्रमा इति उक्तत्वात् सर्वमपि प्रत्यक्षं प्रमैव भवतु सर्वमपि प्रत्यक्षं प्रमा भवति चेत् विरोधः भवत्येव प्रत्यक्षं हि प्रपञ्चग्राहकम् इति अन्यच्च यदि प्रत्यक्षं प्रमा नास्ति इति उच्यते चेत् अनुमानस्यापि तत्र उत्थितिः न स्यात् खलु अनुमानस्य प्रत्यक्षपूर्वकत्वात् अनुमानमपि प्रमाणं न शक्यते एवम् अद्वैतिना तदपि स्वीक्रियते किल अद्वैती तावत् प्रत्यक्षं भ्रमविलक्षणत्वेन अनिश्चितं चेत् तन्मूलकं सर्वमपि भ्रमविलक्षणत्वेन अनिश्चितमित्येव अद्वैती वदेत् इतः परम् अन्योपि तत् संशयः क्रियते तेन परन्तु अस्माकं मते भ्रान्तिस्थले विषयः उत्पद्यते इति स्वीक्रियते अनिर्वचनीयं रजतं जायते इति स्वीक्रियते अस्माभिः लौकिकसमीकरणजन्यत्वं भ्रमस्य अस्ति
अस्ति अतः लौकिकसन्निकर्षजन्यं यद्यत् तत् सर्वं प्रमा इति पौरुषेण उक्तं कथं सङ्गच्छते इति चेत् तत्र शान्तेः सन्निकर्षजन्यत्वं नास्ति इति भगवता उपवर्षेण उक्तमस्ति। एवमेव शान्तेः स्मृतित्वमेव सर्वैरपि उच्यते। रजतांशे स्मृतित्वमेव वदन्ति बहवः आचार्याः। वस्तुतः तत्त्वमस्यादि वाक्योक्तं प्रत्यक्षं न भवत्येव, शब्दजन्यप्रत्यक्षम् इत्युक्ते नास्त्येव। कुतः इति चेत् तत्तत् सामग्र्याः काचन व्यवस्था वर्तते। काचन व्यवस्था वर्तते। इन्द्रियादिसन्निकर्षकहितसामग्री प्रत्यक्षं जनयति। शब्द वृत्तिज्ञानादिघटिता सामग्री शब्दबोधं जनयति। यदि शब्दघटिता सामग्री प्रत्यक्षं जनयेत् तर्हि संकरः भवेत्। अयमेकः दोषः। द्वितीयः दोषः वर्तते कथञ्चित् तत्र कारणान्तरसमवधानेन शब्दस्य प्रत्यक्षजनकत्वं यदि स्वीक्रियते तर्हि तत्र दशमस्तमसीति दृष्टान्तः अयुक्तः। तत्र पुरोवर्तिनं पुरुषं विशेषीकृत्य दशमत्वं तत्र ज्ञानेन विषयीक्रियते। तच्च दशमत्वं प्रत्यक्षविषयो न। यदि तथा दशमत्वं प्रत्यक्षविषयः इत्युच्यते तत्र धर्मवांस्त्वमसि इति कार्तान्तिक उपदेशेन तत्र त्वं शब्दे गृहीते तत्र पुरोवर्तिनः पुरुषस्य स्वविषयकप्रत्यक्षम् इव धर्मस्यापि तद्विशेषणीभूतस्य प्रत्यक्षं स्यात् इत्यादिकं तु आचार्यैः उक्तमस्ति न्यायपरिषद्यादौ। इतः परम् अन्यापि युक्तिः उच्यते। प्रत्यक्ष आगमविषये भवता कथञ्चित् वक्तुं शक्यते एवं तत्र विशुद्धकारणजन्यत्वम् अविशुद्धकारणजन्यत्वं भ्रमविलक्षणत्वेन अनिश्चितत्वं प्रत्यक्षे इत्यादिकं वक्तुं शक्यते। भेदाभेदश्रुतिविषये कथम्? उभयोः श्रुत्योः विशुद्धत्वात् तत्र पूर्वेण श्रुतिवाक्येन परस्य श्रुतिवाक्यस्य बाधा स्वीकर्तव्य एव। इदं तावत् शास्त्रदीपिकाकारेण उक्तमस्ति। शास्त्रदीपिकाकारैः औत्पत्तिकसूत्रे अद्वैतखण्डनं विस्तरेण कृतमस्ति। तत्रत्याः विषयाः श्रीभाष्यकारैरपि तत्र आदृताः सन्ति। तत्प्रत्यक्षं तावत् प्रपञ्चसद्भावग्राहकमिति सत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षमनिमित्तं विद्यमानोपलम्भनत्वात् इति वदता जैमिनिना तत्र विद्यमानमेव प्रत्यक्षेण विषयीक्रियते इत्युक्तम्। तेन प्रपञ्चस्य ग्राहकं प्रत्यक्षं प्रपञ्चसद्भावे प्रमाणम् इति उक्तं भवति। अविद्यमानत्वे प्रपञ्चस्य प्रत्यक्षत्वमेव न स्यात्। विद्यमानोपलम्भनत्वात् इति सूत्रकारः वदति। अपि च आगमेन प्रत्यक्षबाधः सम्भवति। प्रत्यक्षं शीघ्रप्रवृत्तं सर्वेभ्यः बलीयः इति। एवञ्च शीघ्रप्रवृत्तेन प्रत्यक्षेण असञ्जातविरोधिना विरुद्ध अद्वैतश्रुतिवाक्यं न प्रमाणं प्रमाणान्तरविरोधाभावे सत्येव शास्त्रस्य प्रमाणत्वात् प्रमाणान्तरविरोध सम्पादनार्थं नियमेन प्रत्यक्षादेः अपेक्षितत्वात् नियतपौर्वापर्यवत्वात् प्रत्यक्ष शास्त्रयोः असञ्जातविरोधित्वन्यायेन
प्रत्यक्षमेव तत्र प्रबलम् शास्त्रं दुर्बलं प्रतिबध्यते अद्वैत बोधकं शास्त्रम् सिद्धान्ते तु यद्ब्रह्मणो गुणशरीर विकार जन्म कर्मादि बोधक विधि प्रतिषेध वाचः अन्योन्य भिन्न विषया न विरोध गन्धम् अर्हन्ति तन्न विषय प्रतिषेध बाध्याः इति तत्त्वसारोक्तरीत्या सिद्धान्ते तावत् तत्र भेद निषेधक श्रुतीनाम् अन्यपरतया व्याख्यानं क्रियते गुण निषेधः हेय गुण निषेधपरः विशेष निषेधः निर्विशेषम् इति श्रुतिः अस्ति चेत् तत्र निर्विशेषा पुरी इत्यत्र यथा विशेषशब्दः कस्यचित् विशेषस्य प्रतिपादकः तद्वत् भवति इत्यादिकं तत्र तत्र द्रष्टव्यम्। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत प्रवेश।